श्रीकृष्णकवचम्। प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलम् बर्हि पिञ्छलसन्मौलिं शरच्चन्द्रनिभाननम् राजीवलोचनं राजद् वेणुनाभूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसम् भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितम् नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनम् वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवतीपतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलम् बर्हि पिञ्छलसन्मौलिं
शरच्चन्द्रनिभाननम् राजीवलोचनं राजद् वेणुनाभूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसम् भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवतीपतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसनमौलिं शरच्चन्द्रनिभाननम् राजीवलोचनं राजद् वेणुनाभूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसम् भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या
मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवतीपतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हिपिञ्छलसनमौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद् वेणुनाभूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु
जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवती पतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हि पिञ्छलसनमौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद् वेणुनाभूषिताधरम् दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनासनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो
नाभिद्वारवती पतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हि पिञ्छलसन्मौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवती पतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस्
सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हि पिञ्छलसनमौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजत् वेणुनाभूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितम् नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवतीपतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात् प्रणम्य देवं विप्रेशं प्रणम्य च सरस्वतीं प्रणम्य च मुनीन् सर्वान् सर्वशास्त्रविशारदान् श्रीकृष्णकवचं वक्ष्ये श्रीकीर्तिविजयप्रदम् कान्तारे पतिदुर्गे च
सदा रक्षाकरं नृणाम् स्मृत्वा नीलाम्बुदश्यामं नीलकुञ्चितकुन्तलं बर्हि पिञ्चलसनमौलिं शरच्चन्द्रनिभाननं राजीवलोचनं राजद् वेणुना भूषिताधरं दीर्घपीनमहाबाहुं श्रीवत्साङ्कितवक्षसं भूभारहरणोद्युक्तं कृष्णं गीर्वाणवन्दितं निष्कलं देवदेवेशं नारदादिभिर्चितं नारायणं जगन्नाथं मन्दस्मितविराजितं जपे देवमिमं भक्त्या मन्त्रं सर्वार्थसिद्धये सर्वदोषहरं पुण्यं सकलव्याधिनाशनं वसुदेवसुतः पातु मूर्धानं मम सर्वदा ललाटं देवकी सूनुः भ्रूयुग्मं नन्दनन्दनः नयनौ पूतना हन्ता नासां सकटमर्दनः यमलार्जुनहृतकर्णौ की कपोलौ नगमर्दनः दन्तान् गोपालकः पोतु जिह्वां हयङ्गवीनभुक् ओष्ठं धेनुकजित्पाया दधरं केशिनाशनः चिबुकं पातु गोविन्दो बलदेवानुजो मुखम् अक्रूरसहितः कण्ठं कक्षोदन्तीवरान्तकः भुजोच्चारुणहारिर्मे करो कंसनिषूदनः वक्षो लक्ष्मीपतिः पातु हृदयं जगदीश्वरः उदरं मधुरानाथो नाभिद्वारवतीपतिः रुक्मिणीवल्लभपृष्ठं जगनं शिशुपालः उरुपाण्डवदूतो मे जानुनी पार्थसारथिः विश्वरूपधरो जङ्घे प्रपदे भूमिभारहृत् चरणो यादवः पातु पातु विघ्नोऽखिलं वपुः दिवापायज्जगन्नाथो रात्रो नारायणः स्वयं सर्वकालमुपासीरस् सर्वकामार्थसिद्धये इदं कृष्णबलोपेतं यः पठेत् कवचं नरः सर्वदार्तिभयान्मुक्तः कृष्णभक्तिं समाप्नुयात्। श्रीकृष्णकवचं श्रीकृष्णार्पणमस्तु। ॐ श्रीकृष्णाय नमः।